rajasavattamano niveshayan namrutam matyancha hiranyayena savitarathena devo yati bhuvana vipashyanna om agnin dutam vrani mahe hotaram vishvavedasam asya yajnasya sukratum om kadrutraya prachetase medhushtamayatavyase voce mashantamagum hrude adhidevata pratyadhidevata sahitaya suryaya namaha Svasametute vishvatas soma vrushniyam bhavavajasya sangate om apsume soma abravedantar vishvani bheshaja agvincha vishvasham bhavavapascha vishvabheshaje om Gauri mimaya salila nitakshatye kapade dvipade sachatushpade ashtapade navapade babhuvushe sahasra kshara parame vyoman adhidevata pratyadhidevata sahitaya chandramase namaha Agnirmurdha divah kakutpatih prithivya ayam apagum retakum sijinvate om syona prithivi bhavan rakshara niveshani yachha nashyanna sapratha om Kshetrasya patina vayakum hitene vajayamase Gamashvam posha yitnvasana mruda tidruse Adhidevata pratyadhidevata sahitaya Angarakaya namaha Yasvagne pratijagruhyena mishtapur Sagun srujetha mayancha Punah krunvak kustva pitarayyuvana manvata kumsi Tvaitantu metam Om Idam vishnar vichakravetre dhanita dhepadam Samudhamasya pagum sure Om Sahasrashirsha purushaha Sahasrakshas sahasrapat Sabhumim vishvata vrutva Atyatishthatna shangulam Adhidevata pratyadhidevata sahitaya Buddhaya namaha Om Brihaspati atiyadaryo arhatyumadvibhatikratu majjaneshu Yajjeda yajchava satta prajatata dasma sutra vinandhegi chitram Om Brahma jajjanam prathamam purastatvise matasurucho vena ava Sabudhriya upava asya vishtha satascha yonima satascha vivaha Om
इन्द्रं वो विश्वतस्परिहवामहे जनेभ्यः अस्माकमस्तु केवलः अधिदेवता प्रत्यधिदेवता सहिताय बृहस्पतये नमः ॐ शुक्रन्ते अन्यत्यजतन्ते अन्यद्विषरूपे अहनीत्योरिवासे विश्वाहि माया अवसिस्वधावो भद्राते मूष निहरातिरस्तु ॐ इन्द्राणि मासु नारिषु सुपत्रे महमश्रवम् न ह्यस्य अपरं च न जरसामरते पतिः ॐ इन्द्रमरुत्वैक पाहि सोमं यथाशा याते अपि वस्तुतस्य तव प्रणीते तव शूरशर्मन्नाविवासन्ति कवयस्तु यज्ञाः अधिदेवता प्रत्यधिदेवता सहिताय शुक्राय नमः शमग्निरग्निभिस्करच्छन्नस्तपतु सूर्यः शंवातो वात्वरप अपसृधः ॐ यमाय सोमगुं सुनुत यमाय जुहुता हवेः यमगुंह यज्ञो गच्छत्यग्निदूतो अरङ्कृतः ॐ प्रजापतेन त्वदेतान्यन्यो विश्वा जातानि परि बभूव यत्कामास्ते जुहुस्तन्नो अस्तु वयक्कुस्यामपतयोरयीणाम् अधिदेवता प्रत्यधिदेवता सहिताय शनैश्चराय नमः ॐ कयानश्चित्र आभुवदूते सदा वृधः सखा कया शचिष्ठया वृता आयङ्गौः पृष्णिरक्रमेतसनम् मातरम् पुनः पितरम् च प्रयन् सुवः ॐ नमो अस्तु सर्पेभ्यो ये केश पृथिवी मनो ये अन्तरिक्षे ये दिवितेभ्यः सर्पेभ्यो नमः अधिदेवता प्रत्यधिदेवता सहिताय राघवे नमः ॐ केतुं कृण्वन्न केतवेपेशो मर्या अपेशसे समुषद्भिरजा यथाः ॐ सचित्रचित्रम् चितयन्तमस्मे चित्रक्षत्रचित्रतमम् वयोधाम् चन्द्रम् रयिम् पुरुवीरम् बृहन्तम् चन्द्रचन्द्रभिर्गृणते युवस्व ॐ ब्रह्मा देवानाम् पदवेः कवीनाम् ऋषिर्विप्राणाम् महिषो मृगाणाम् श्येनो गृध्राणो गुस्वधितिर्वन नागुं सोमः पवित्रमत्येतिरेभन्न अधिदेवता प्रत्यधिदेवता सहिताय केतुगणाय नमः ॐ इन्द्रम् वो विश्वतस्परिहवामहे जनेभ्यः अस्माकमस्तु केवलः पूर्वदिग्भागे
इन्द्राय नमः ॐ अग्निं दूतं वृणीमहे होतारं विश्ववेदसं अस्य यज्ञस्य सुक्रतुम् आग्नेय दिग्भागे अग्नये नमः ॐ यमाय सोमकुं सुनुत यमाय जुहुता हविः यमगुंह यज्ञो गच्छत्यग्निदूतो अलङ्कृतः दक्षिणदिग्भागे यमाय नमः ॐ मोषुणः परा परा निररतिर्दुर्हणावधीत् वदीष्टतृष्णया सह निररतिदिग्भागे निररतये नमः इमं मे वरुणश्रुधि हवमद्या च मृडय त्वामवस्युराचके पश्चिमदिग्भागे वरुणाय नमः ॐ तव वायव्रतस्पते त्वष्टुर्जा मातरद्भुता आवांस्यावृणीमहे वायव्यदिग्भागे वायवे नमः ॐ सोमो धेनुगुं सोमो अर्वन्तमाशुकुं सोमो वीरं कर्मण्यं ददातु सादन्यं वितथ्यकुं सभेयं पितुश्रवणय्यो ददाश तस्मै उत्तरदिग्भागे कुबेराय नमः ॐ तमीशानञ्जगतस्थस्तुषस्पतिं धियं जिन्वमवसे होमगे वयम् पूषा नो यथा वेदसा वसद्रुधे रक्षिता वायुरदब्ध स्वस्तये ईशान्यदिग्भागे ईशानाय नमः ॐ जातवेदसे सुनवाम सोममरातीयतो निदहाति वेदः स नः पर्षदति दुर्गाणि विश्वानापि वसिन्धुं दुरितात्यग्निः दुर्गायै नमः ॐ गणानां त्वा गणपतिगुम्भवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आन शृण्वन्नोतिभिः सेदसादनं महागणाधिपतये नमः ॐ क्षेत्रस्य पतिना वयगुम्भितेनेव जयामसि गामश्वं पोषयित्वासनो मृणातीदृशे क्षेत्रपालकाय नमः ॐ यत इन्द्रभयामहे ततो नो अभयं कृधे मघवञ्छग्धितव तन्न ऊतये विद्विषो विमृधो जहे स्वस्तिदा विशस्पतिर्वृत्रः विमृधो वशी वृषेन्द्रः पुरेतुनः स्वस्तिदा अभयङ्करः अभयङ्कराय नमः ॐ वास्तु
चतुष्पते प्रतिजानी किस्मान् स्वावेश अनमीव भवानः यत्वे महे प्रतितन्नो जुषस्वशन्न एधि द्विपदेशं चतुष्पदे वास्तु पुरुषाय नमः।